ॐ ह्रीं श्रीं क्लीं ऐं आरम्भं मं हं सं तं पं बं बं मं मं हं हं सं सं तं तं पं पं झं झं झिं झिं छिं छिं द्रां द्रां द्रीं द्रीं द्रामेन्द्रावय। ॐ नमो आराते भगवते श्रीमते पावेतजलनाभिसिञ्च्यामिति स्वाहा। ॐ ह्रीं श्रीं विश्वादेवीरान्ताञ्जलने स्नेपामिति स्वाहा। ॐ ह्रीं श्रीं विश्वादेवीरान्ताञ्जलने स्नेपामिति स्वाहा। ॐ ह्रीं श्रीं विश्वादेवीरान्ताञ्जलने स्नेपामिति स्वाहा। ऐसे प्रभोज की शांति मुद्रा को नमन जल से करें, जल से करें, मन से करें, अभिषेक जिन्वर का करें। ऐसे प्रभोज की शांति मुद्रा को नमन जल से करें, जल से करें, मन से करें, अभिषेक जिन्वर का करें। कहने जिनवर का अभिषेक आई सारे नगरी, कहने जिनवर का अभिषेक आई सारी नगरी, हो आई सारी नगरी, हजो में जनता सागरे। कहने जिनवर का अभिषेक आई सारी नगरी, आए भक्त देखो जल गगरी। कन्ने जिनवर का अभिषेक आई सारी नगरी, हो आई सारी नगरी, हजो में जनता सागरे। कन्ने जिनवर का अभिषेक आई सारे नगरी। ॐ ह्रीं श्रीमन्तं भगवन्तं कृपालसन्तं श्री विश्वादि महाविपरं चतुर्विस्थितङ्कर परं देवम् आधनाद्य मध्यलोके जम्मूद्वीपे भरतक्षेत्रे आरखण्डे भारतदेशे गौतमबुद्धनगरे सोनपुरा ग्रामे एतत् श्री शान्तिनाथ दिगम्बर जिनचेतल 20 25 मासानुमासे मा फागुन मासे कृष्ण पक्षे तिथौ सप्तमी दिन बुधवार से पूर्ण विलन श्री शांतिनाथ भगवान सुसानिध्य मुनि आर्यका सर्वसविकणां सकल कर्म छायतां चतुर्कलशाभिषेकं करोमि स्वाहा। श्री आदिनाथ जी, श्री अजितनाथ जी, श्री शंभुनाथ जी, श्री अभिनंदन जी करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिवनपते सुगन्धे चन्दनाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिवनपते सुगन्धे चन्दनाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिवनपते सुगन्धे चन्दनाभिषेकं करोमि स्वाहा। क्लीं त्रिवनपते मौसमी रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिवनपते मौसमी रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिवनपते मौसमी रसाभिषेकं करोमि स्वाहा। क्लीं क्लीं त्रिवनपते डाळिं रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिवनपते डाळिं रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिवनपते डाळिं रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिवनपते नारिकेल रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिवनपते नारिकेल रसाभिषेकं करोमि स्वाहा। ॐ ह्रीं श्रीं क्लीं त्रिवनपते नारिकेल रसाभिषेकं करोमि स्वाहा। इन्द्रपि चम्पकागये पुष्पैरनेकरलिभि हुताग्रे श्रीमाजिनेन्द्र तदिगं युगं यजेऽहम्। ॐ ह्रीं सोम्नः सुप्रदाय पुष्पव्यष्टिं करोमि स्वाहा। ॐ नमः सिद्धेभ्यः, ॐ नमः सिद्धेभ्यः, ॐ नमः सिद्धेभ्यः श्री वीतरागाय नमः। ॐ नमो आरते भगवते श्रीमते पास्तिथंकराय द्वादश गण परिवेष्टिताय सुकुल ध्यान पवित्राय सर्वाज्ञ स्वयंभुवे सिद्धाय बुद्धाय परमात्मने परम सुखाय त्रैलोक्यमय व्याप्ताय अनंत संसार चक्र परिमर्दनाय अनंत दर्शनाय अनंत ज्ञानाय अनंत सुखाय अनंत वीर्याय त्रैलोक्य वसंकराय सत्य ज्ञानाय सत्य ब्राह्मणे धन्यन फणा मंडल मंडिता ऋषि आर्यका श्रावक श्राविका प्रमुख चतुसंग सर्ग विनाशनाय घाति करम विनाशनाय अघाति करम विनाशनाय अवायम छिंद छिंद विंद विंद मृत्योम अतिगामं रतिगामं क्रोधं सर्वोपसर्गं सर्वविघ्नं सर्वभयं सर्वराज्यभयं सर्वअग्निभयं सर्वशत्रुभयं। सर्वचोरवयं सर्वदुष्टवयं सर्वमृगवयं सर्वात्मं चक्रवयं सर्वपरमन्त्रं सर्वसूरोगं सर्वक्षयरोगं सर्वकुष्ठरोगं सर्वकूरोगं सर्वनरमारीं सर्वगजमारीं सर्वास्वमारीं सर्वगौमारीं सर्वमहिषमारीं सर्वधान्यमारीं सर्ववृक्षमारीं सर्वगुलमारीं सर्वपातमारीं सर्वपुष्पमारीं सर्वफलमारीं सर्वराष्ट्रमारीं सर्वदेशमारीं सर्वविस्मारीं सर्ववितासाग्निवयं सर्ववेदनीयं सर्वमोहिनीयं सर्वकर्माष्टकम्। ॐ सुदर्शन महाराज मम चक्र विक्रम तेजवल सौरवीर शांतिं कुरु कुरु सर्वजनानंदनम सर्वभ्यानंदनम सर्वगोकुलानंदनम सर्वग्राम नगर खेट करो मट्टन पत्तन दोनमुख संवाहानंदनम सर्वलोकानंदनम सर्वदेशानंदनम सर्व इजमहानंदनम सर्व दुःखम हन हन दह दह पच पच कुट कुट शीघ्रम शीघ्रम यत् सुखं तिषु लोकेषु व्याधि विशन भजतम अभ्यं क्षेम महारोग्यं स्वस्तिरस्तु विद्यते सिंहस्तु कुल गोत धन धानान सदास्तु। चंद्र पैव बांस पूज मल्ली वर्धमान पुष्पदान शीतलनाथ मुनि सुब्ब नेमिनाथ पास्तितंकरभ्यो नमः। श्री शांतिरस्तु सिंहस्तु जयोस्तु नित्यमार्गमस्तु सर्वेषां पुष्टिरस्तु तुष्टिरस्तु समृद्धिरस्तु कल्याणमस्तु सुखमस्तु अवृद्धिरस्तु कुल गोत्र धन धानां सदास्तु। श्री सद्धरम बल आयु आरोग्य समृद्धिरस्तु सदास्तु। ओम व्रीं आर्हं नमो संपूर्ण कल्याण मंगल पुष्यास्य भवतु। ओम नमो आर्हते भगवते श्रीमते प्रतीक्षणा से दुष्कल्मषाय दिव्य तेज मूर्ति नमः। श्री शांतिनाथाय शांति कराय सर्व पाप प्रणाशनाय सर्व विघ्न विनाशनाय सर्व रोगाप मृत्यु विनाशनाय सर्व परकचित विनाशनाय सर्व क्षाम डामर विनाशनाय। ओम ह्रां ह्रीं ह्रूं ह्रौं ह्रा अस्या उष नमः। सर्व दिश चतुर्विसंग तथैव सर्व विशस्य तथैव। श्रीमान नीरज कुमार जी जैन समस्त सपरिवारस्य संस्थानम अभयदानं समस्त परिवारस्य संस्थानं ज्ञानदानं समच्छाच्छत्राय समस्त परिवारस्य सर्वे शांतिं कुरु कुरु तुष्टिं कुरु कुरु पुष्टिं कुरु कुरु वसः स्वाहा। शांति शिरोधित जिनि सरशासनानं शांति निरंतर तपो भव भावितानं शांति कसाय जय जाम्बित वे भिवानां शांति स्वभाव महिमानिमुपागतानां संपूजिकानां प्रतिपालकानां यतीन सामान्य तपोधनानां देशस्य राष्ट्रस्य पुरस्य राज्ञा करोतु शान्तिं भगवज्जिनेन्द्र करोतु शान्तिं भगवज्जिनेन्द्र करोतु शान्तिं भगवज्जिनेन्द्र। जय बोले श्री शांतिनाथ भगवान की। मंगल गाने रवा कोले जिन गए जिन अभिषेक महम्य जी। ओम ब्रीं विश्वादि वीरांत विषय उपरांत श्री शांति धारा पुण्यर्घं निर्वामदे स्वाहा। अत्र त्रयं तव विभाति शशाङ्किकान्ते मुच्चे स्थितं स्गिते भानुकरे प्रतापं मुक्तापलाप्यकरजाल विभति शोभं प्रख्यापयात्र जगता परमेश्वरत्वम्। ॐ ह्री अष्टप्रात्यर्मध्ये चमरद्वयं स्थापयामि। जय हो। कुन्दावदात चलचामर चारु शोभ्रं व्यभ्राजते तव वपो कलदोद्यगान्धम् उच्च शशाङ्क शुचिनिरजरवारिदार मुच्चे स्थितं स्वर्गरेर्विसातिकुम्भ। ॐ ह्री अष्टप्रात्यर्मध्ये चमरद्वयं स्थापयामि। जय हो। ले आठों शुचि सारता को अर्घ करूं तुमको अर्पो भवतार भवतर मोक्ष वरो। चौबीसों श्री जिन चंद आनंद गंध सही पद जजत हरत वंदे भावत मोक्ष मई। ओम ह्रीं विश्वादि वीरंतेभ्यो नत प्रातः गणवंदे स्वाहा। निर्मल नीरव गंध सुअक्षत पुष्प चरुले मन हर्षाय दीप धूप फल अर्घ सुले कर नाचत ताल मृदंग बजाय। श्री आदिनाथ जी के चरण कमल पे बल बल जाऊं मन बचकाय। हे करुणा निधि भाव दुख मेटो याते मैं पूजो कृपा। ओम निशि आदना जिनंदाय अनप्रत्य अर्घन प्रामिति स्वाहा। पुनीत आठों अंग नमो पूजो अष्टम जिनमीत अष्टन अवन गमो। श्री चंदनाथ दुति चंद चंद लगे मन बस्तन जजत आनंद आत्म ज्योत जगे। ओम निशि चंदा पूजनंदाय अनर्प्रत्य अर्घम नृपामिति स्वाहा। गदारे आनंदकारी दग प्यारी तुम हो भावतारी करुणाधार याते थारी शरनारी। श्री शांति जिने समनुत चक्रे सम ब्रचक्रे सम चक्रे सम हनि चक्रे सम गौण देशम दयामृते सम अक्रे सम। ओम निशि शांतराजनंदाय अनर्प्रत्य अर्घम नृपामिति स्वाहा। अब शीतलनाथ भगवान का अर्घ। सो श्री फलादि वसु प्रासक द्रव्य साजे नाचे रचे मजत बजत सजवाजे। रागादि दोष मल मर्दन हेतु एवा सरसों पदाम तव शीतलनाथ देवा। ओम श्री हंसागन श्री लंगस्था श्री शीतलनाथ अनर्प्रत्य अर्घम नृपामिति स्वाहा। जल गंधे आदि मिलाए आठों द्रव्य अर्घ सजों बरों पूजो चरण रज भगत जुत जाते जगत सागर तरों। शिव सात करत सनात्म सुव्रत नाथ मुनि गुण माल है तसु चरण आनंद भरन तारन तरन विदर विशाल है। ओम निशि अहिंसा केंद्र श्री लंगस्था श्री मुनि सुवर्ण जिनंदाय अनर्प्रत्य अर्घम स्वामिति स्वाहा। निर्मल नीर सुशीतल चंदन अक्षत अक्षत पुष्प चरू उज्ज्वल दीपक धूप सुवासित श्रेष्ठ फलों का अर्घ करूं। अष्ट द्रव्य का अर्घ समर्पण भक्ति भाव का अर्पण है। एक अलौकिक दर्पण के विधि पूजा एक समर्पण है। ओम नीति तंकरणेश्वरा श्री गोमय नदी मद स्थाय श्री नवीना जिनंदाय अनर्प्रत्य अर्घम नृपामिति स्वाहा। रोग ताप छय काम क्षुधा तुम पाप भय विरमण दुख कारी जीत चुके हैं आप जिनेश्वर हुए सुपर के अघारी। अष्ट द्रव्य का अर्घ चढ़ा कर करते भक्ति समर्पित हैं। द्रव्यों की क्या क्या कथा हृदय हमारा अर्पित है। ओम निशि तीर्थंकर मिश्राय गोमय नदी तट स्था श्री निम्ना जरंदाय अनर्प्रत्य अर्घ नृपामिति स्वाहा। गंध आस्थान पुष्प चरु लीजिए दीप धूप श्री फलादि अर्घ दीजिए। पारसनाथ देव सेवे आपकी करूं सदा पारसनाथ देव सेवे आपकी करूं सदा दीजिए निवास मोक्ष भूलिए नहीं कदा। ओम निशि पार्थना जरंदाय अनर्प्रत्य पुनर्मिति स्वाहा। तन मन मोद धरूं गुण गाऊं भवदधि पार पूजत पाप हरूं। श्री वीर महायति वीर सन्मति नायक हो जय वर्धमान गुण धीर सन्मति दायक। ओम निशि महाविजनंदाय अनर्प्रत्य अर्घम पामिति स्वाहा। पाया ना निज के गुण निज में पाने को प्रभु अर्घ संजो कर लाया हूँ। हे बाहुबली तुम चरणों में सुख संपत्ति पाने आया हूँ। ओम निज गोमटी सभा वाली स्वामी जनेन्द्र नमाने पद प्राप्त अर्घ नवामते। अरु दीप धूप यदि फल लावे पूजा को ठानत जो तुम जानत सो नर ज्ञानत सुख पावे। तीर्थंकर की दुन गण धड़न सुनि अंगर चीचन ज्ञानमयी सो जिन वरवाणी शिव सुख जाने त्यो वन माने पूंजमयी। ओम ह्रीं जिन मुकुट सरस्वती वे नमः अनर्घ प्राप्त अर्घ दे। नश्वर पद मद कारण लक्कर जग के पद को छोड़ दिया। अनर्घ पद को पानी अति वर्ष विषय नाता जोड़ दिया। शांति सागर आचार्य गुरु के पद में अर्घ चढ़ाता हूँ। आत्म शांति पाने चरणों में सविनय शीश नवाता हूँ। ओम ह्रीं चरिच कुवर्ती आचा कुवर्सी शांति सागर जी मुनिंद्र नमन पद प्राप्त अर्घ दे। जगदी के ईस नवाती शीस आत्महित काजा अभिषेक करें जिन राजा। नंदीश्वर अनुपम जिन मंदिर, जिन प्रतिमाएं अतिशय सुंदर। भक्ति में झूमे इंद्र बजावे बाजा, अभिषेक करें जिन राजा। हर कलशों में जल ला करके, सुर सुर वित गंध मिला करके, सौधर्म इंद्र सिरधार सिंधु सा साजा, अभिषेक करें जिन राजा। जिन वर जगदी के ईस नवाते, शीस आत्महित गाजा, अभिषेक करें जिन राजा। सब भक्त इंद्र सहयोग करे, इंद्राणी मंगल पाते वर, मुक्ता रत्नों सी वृष्टि लके अकहाजा, अभिषेक करें जिन राजा। जिन वर जगदी के ईस नवाते, शीस आत्महित गाजा, अभिषेक करें जिन राजा। अभिषेक करें सुख मिलता है, भवि कर्म मेल सब दिलता है, सनिमति एक चित पल। मैंने प्रभु जी के चरण पखारे, मैंने प्रभु जी के चरण पखारे। हो प्रासुक जल के कलश श्री जिने, प्रासुक जल के कलश श्री जिने, प्रतिमाओं पर ढारे, मैंने प्रभु जी के चरण पखारे, मैंने प्रभु जी के चरण पखारे। वे तेरागे अरे हंत देव के, वे तेरागे अरे हंत देव के, गुंज जय जय कारे, मैंने प्रभु जी के चरण पखारे, मैंने प्रभु जी के चरण पखारे। चैणा बुझय से परस करत ही, चैणा बुझय से परस करत ही, छाए हर से अपारे, मैंने प्रभु जी के चरण पखारे, मैंने प्रभु जी के चरण पखारे। हो पावन तन्ने मन्ने नयन भय सवे, पावन तन्ने मन्ने नयन भय सवे, दूरे भय अंधियारे, मैंने प्रभु जी के चरण पखारे, मैंने प्रभु जी के चरण पखारे। जय बोलिए श्री शांतिनाथ भगवान के जय। नाम उच्चारणेन मनसो वचसो विशुद्धिं स्थापनं करोमि स्वाहा।